ईश्वरी सर्वभूतानां तामियोपे श्रियं श्री महाकाली महालक्ष्मी महासरस्वती दुर्गा मेघापरदेवी नदावक्ति बाला त्रिपुरदेवी नदावक्ति परिमल चंदनां समर्पयामि उद्योग पस्तयिंदी ओम हरिद्रार्जिदेवी सका सौभाग्यदायिनी तस्मात् तं पूजायमग्रह सुखं शान्तिं प्रयच्छामि श्री महाकाली महालक्ष्मी महासरस्वती बाला त्रिपुरदेवी नदावक्ति अलंकरणार्थं हार्दिकं समर्पयामि ఆభరణం గాజులు తీసుకున్నప్పుడు శ్రీ దుర్గాంబికావతి ఆవరణాన్ని భావ పుష్పాన్ని సమర్పయామి అలాగే सर्वाभरणानि समर्पयामि मरला निशूल पट्टुकोंडि कर्तमेन प्रजाभूतामयी संभवा कर्तमा स्वयं वासमय मादुलम मातरम पद्ममाले माल्या गणेशवृन्दानि माल्याप्यानि देनि भक्ताः मया हतानि पुष्पाणि पूजार्थं ग्रहदिदाप्यं श्री महाकाली महालक्ष्मी महासरस्वती श्री बाला त्रिपुरदेवी नदावक्ति पुष्पमालानि दक्षिणां समर्पयामि अला वेयंడి నమస్తే థ్యాంక్ యూ ओम दुर्गाय नमः पादौ पूजयामि गिरिजाय महाकल्पं पूजयामि अपर्णाय महाजारणे पूजयामि हरप्रियाय महावरं पूजयामि पार्वत्याय महागणिं पूजयामि आर्याय महानाभिं पूजयामि जगन्मात्रे महाधरं पूजयामि मंगलाय महाघोषं पूजयामि शिवाय महाहृदयं पूजयामि महेश्वराय महागण्डं पूजयामि विश्ववन्दे नमः स्कन्दं पूजयामि काल्याय महावहुं पूजयामि आभ्यां हस्तं पूजयामि वरदाय महामुखं पूजयामि सुमन्याय नमः नासिकं पूजयामि महालक्ष्मी नमः नेत्रे पूजयामि अंबिके नमः शिरः पूजयामि परदेवी नमः सर्वज्ञानि पूजयामि కుంకుమ తీసుకొని శ్రీ మాత్రే నమః అనుకుంటూ మధ్య వెలుగుండా అలా కొద్ది కొద్దిగా కుంకుమ పూజిస్తానండి శ్రీ మాత్రే నమః అనుకోండి ओम दुर्गाय नमः ओम लक्ष्मी नमः ओम ललिताय नमः ओम श्री मात्रे नमः ओम महाराज्ञे नमः ओम श्रीमत्सहस्रेश्वराय नमः चिदग्निकुंडा संभूताय नमः ओम देवकार्या समुद्योताय नमः उद्यान दूरसहस्रप्रभाय नमः ओम दुर्गाय नमः ओम नित्याय नमः आनंदनित्याय नमः ओम गंधन्ये नमः ओम शिवाय नमः ओम उमाय नमः ओम रमाय नमः ओम सत्याय नमः ओम अनंताय नमः ओम निष्ठलाय नमः ओम अमराय नमः ओम शांताय नमः ओम महेश्वराय नमः नित्याय नमः शाश्वताय नमः परमाय नमः क्षमाय नमः अचिन्त्याय नमः केवलाय नमः अनंताय नमः शिवात्माय नमः परमात्मने नमः अनादाय नमः अव्ययाय नमः शुद्धाय नमः सर्वाज्ञाय नमः सर्वालयाय नमः पाचालाय नमः एकानेकाविभागस्थाय नमः मायातीताय नमः सुनिर्मलाय नमः महामहेश्वराय नमः ओम सत्याय नमः महादेवे नमः ओम निरंजनाय नमः ओम काष्ठाय नमः सर्वान्तरस्थाय नमः ओम विरक्ते नमः अद्वैताय नमः ओम सर्वाय नमः ओम सर्वात्मने नमः विश्वाय नमः ज्योतिरूपाय नमः अक्षराय नमः अमृताय नमः शान्ताय नमः
महामायाय नमः शंकुशराय नमः मूलाप्रकृते नमः ऋषिकाय नमः संसारयोने नमः सकलाय नमः सर्वासिद्धि समुद्भवाय नमः संसारफलाय नमः द्वाराय नमः अग्निरीक्षराय नमः पुरासराय नमः प्राणशक्त्यै नमः सेव्ये नमः योगिन्ये नमः नमकाय नमः महाभूतये नमः बुद्धाशराय नमः मूलाभक्तिसम्भवाय नमः अनाथन्दगन्धविभाय नमः परस्ताय नमः ओम पुरुषाशरणाय नमः ओम सर्गासतां कृते नमः सदा दुर्वचाय नमः दुर्यताय नमः शब्दागम्याय नमः शब्दामयाय नमः शब्दाख्यानानन्दविग्रहाय नमः प्रधानपुरुषातीताय नमः प्रधानपुरुषात्मिकाय नमः ओम पुराण्याय नमः ओम चिन्मयाय नमः ओम जामिष्टदाय नमः ओम पुष्टिरूपिण्ये नमः पुरन्दरस्थाय नमः ओम कुटस्थाय नमः महापुरुषसंज्ञेताय नमः जन्मामृतराजिताय नमः सर्वाशक्तिस्वरूपिण्ये नमः वाञ्छाप्रदाय नमः अनविच्छिन्नप्रदावायसिन्ये नमः क्षेत्रज्ञे नमः अचिन्त्यशक्त्यै नमः अव्यक्तलक्ष्णे नमः मालाप्रवर्जिताय नमः अनादिमयाय नमः प्रियातयात्वयाय नमः ओम प्रीत्यै नमः ओम प्रकृत्यै नमः गुहावासाय नमः महामयाय नमः नाघोन्नताय नमः तमस्ये नमः धूम्राय नमः विक्तात्मिकाय नमः ओम कृष्णाय नमः ओम रक्ताय नमः ओम शुक्लाय नमः ओम आकारणाय नमः ओम कार्यजनन्ये नमः नित्याप्रसवदारण्ये नमः ओम सर्गाप्रलयविमुक्ताय नमः सृष्टिस्थिताधर्मण्ये नमः ब्रह्मागर्भाय नमः चतुर्विंशस्वरूपाय नमः पद्मवासिन्ये नमः अच्युताहलादिकाय नमः ओम विद्योते नमः ब्रह्मायोन्ये नमः महालयाय नमः महालक्ष्मी नमः समुद्भवाय नमः महेश्वराय नमः महाविमानस्थानमध्याय नमः महान्द्रय नमः ओम सौकुदाय नमः सर्वाधारिण्ये नमः ओम सूक्ष्माय नमः अविद्धाय नमः परमाद्धाय नमः अनन्तरूपाय नमः अनन्तार्थाय नमः पुरुषमोहिन्ये नमः अनेकस्थाय नमः कालत्रयवर्जिताय नमः ब्रह्माजन्मने नमः हरप्रीताय नमः मत्ये नमः ब्रह्मा शिवात्मकाय नमः ब्रह्मा सह विष्णुसम्बोध्याय नमः ब्रह्मज्ञाय नमः ब्रह्मा संज्ञेताय नमः व्यक्ताय नमः प्रथमाजय नमः ओम ब्रह्मा नमः ओम महारात्रे नमः ओम ज्ञानस्वरूपाय नमः ओम वैराग्यरूपाय नमः ऐश्वर्यरूपिण्ये नमः ओम धर्मात्मकाय नमः ब्रह्ममूर्ते नमः ओम प्रतिश्रुता परमाधिकाय नमः अपंयोनाय नमः स्वयंभूताय नमः मास्ये नमः तत्त्वासम्भवाय नमः ईश्वरस्याप्रियाय नमः शङ्कराभ्यसरण्ये नमः ओम भवन्ये नमः ओम रुद्रन्ये नमः महालक्ष्मी नमः ओम अंबिके नमः महेश्वरासम्भूताय नमः ओम मुक्तिप्रदायिन्ये नमः सर्वेश्वराय नमः सर्वावज्ञे नमः नित्यामुक्ताय नमः समानासाय नमः महेन्द्रोपेन्द्रासमेताय नमः सांघर्ये नमः ईशानवद्धिन्ये नमः ईश्वरार्थसनातनाय नमः महेश्वरार्थदेवताय नमः संसारशोषिन्ये नमः पार्वत्यै नमः हेमावस्तुताय नमः परमानन्ददात्रे नमः गुणाग्रहाय नमः योगदाय नमः ओम ज्ञानमूर्ते नमः सावित्रे नमः लक्ष्म्यै नमः श्रिये नमः कमलाय नमः अनन्तगुणागम्भीराय नमः गुरुनीलमणिप्रभाय नमः ओम सरोजिनीनिलयाय नमः ओम गंगाय नमः योगिधिये नमः असुराब्धिन्ये नमः सरस्वत्यै नमः सर्वाद्याय नमः जगज्येष्ठाय नमः सुमंगलाय नमः वाग्देव्ये नमः वरदाय नमः वर्याय नमः कीर्ते नमः सर्वार्थसाधिके नमः ओम वागीश्वराय नमः ब्रह्मावध्याय नमः महावध्याय नमः ओम सुशोभनाय नमः हृदयावध्याय नमः विद्याय नमः धर्मावध्याय नमः आत्माभावदाय नमः स्वाहाय नमः विश्वम्भराय नमः सिद्धे नमः साध्याय नमः वेदाय नमः ओम धृत्ये नमः कृत्ये नमः ओम सकृत्ये नमः ओम संकृत्ये नमः वारावाहिन्ये नमः नरावाहिन्ये नमः पूजाविधन्ये नमः ओम सौम्ये नमः ओम भोगभाजे नमः ओम भोगादाय नमः ओम सोगावत्ये नमः ओम सांकर्ये नमः लोलाय नमः मालाभूषिताय नमः परमेश्वरप्रियाय नमः त्रिलोकसुन्दराय नमः नन्दाय नमः संध्याय नमः कामधात्रे नमः महादेव्ये नमः ओम सुषप्रियाय नमः महामही कौशन्ये नमः पद्मामालाय नमः अगुहारिण्ये नमः विचित्रमकुटाय नमः रमाय नमः कामधात्रे नमः पीतम्बराय नमः दिव्याभूषणाभूषिताय नमः ओम दिव्यज्ञाय नमः सोमवदनाय नमः जगन्सृष्टिदार्भ्याय नमः निर्यन्त्राय नमः यन्त्रावहास्ताय नमः नन्दिन्ये नमः रुद्रकालये नमः
आदित्यवर्णाय नमः कोमर्याय नमः मयूरावाराय नमः पद्मासनाय नमः गौर्याय नमः महाकाल्याय नमः सुराच्युताय नमः आदित्याय नमः नीताय नमः रुद्राय नमः पद्माकृताय नमः वेधाहाराय नमः प्रोवक्षाय नमः केशवाहाराय नमः गुहापुराणिवासिन्य नमः महाबलाय नमः हनुमान्याय नमः रामरूपाय नमः सर्वेश्वराय नमः भस्वाभूत्राय नमः मुक्तिदात्रे नमः ओम पटताक्लेशमञ्जनाय नमः ओम कौशिक्ये नमः ओम गामिन्ये नमः ओम रात्रे नमः श्रीरसावारिण्यसंज्ञ नमः बहुरूपाय नमः स्वरूपाय नमः स्वरूपाय नमः ओम रूपावचिताय नमः भक्ताश्रयमनाय नमः भव्याय नमः भवाभवानासिन्य नमः सर्वाज्ञानदान्य नमः सर्वासरागामध्यन्य नमः पेकस्वान्य नमः सामगीराय नमः पवनकनेल्याय नमः प्रियाय नमः दीक्षाय नमः कृदाराय नमः दीप्ताय नमः ओम महेन्द्राहितापराधिन्य नमः ओम सर्वादेवामयाय नमः ओम दक्षाय नमः समुद्रान्तवासिन्य नमः ओम आकलङ्काय नमः निराधराय नमः नित्यसिद्धाय नमः निरामयाय नमः कामधेनवे नमः बृहद्भुजाय नमः देवत्ये नमः मौनाधावासिन्य नमः निसङ्कल्पाय नमः निरङ्गाय नमः विनयाय नमः विनयप्रदाय नमः ज्वालमालाय नमः सहस्राब्दे नमः देवदेव्ये नमः मनोमयाय नमः सुभगाय नमः ॐ सुविशुद्धाय नमः वसुदेवास्य समुद्भवाय नमः महेन्द्रवेन्द्रभागिन्ये नमः भक्तिगम्याय नमः परावराय नमः ज्ञानाज्ञानाय नमः ओम पराधीराय नमः वेदान्तविषयाय नमः दक्षिणाय नमः ओम दाहिकाय नमः दह्याय नमः सर्वभूताहृदयस्थिताय नमः योगामयाय नमः विभागज्ञानाय नमः ओम महामोहाय नमः गणेश्याय नमः संज्ञाय नमः सर्वसमुद्भवाय नमः ब्रह्मशास्त्रयाय नमः आदित्याय नमः बीजङ्कुरासमुद्भवाय नमः महादित्याय नमः महावत्याय नमः पंचादे नमः प्रज्ञावत्ये नमः संज्ञानाय नमः महाभगेन्द्रसायिन्ये नमः सिंहृत्ये नमः सांगर्ये नमः शान्त्ये नमः धन्दार्वाणगणसेविताय नमः विश्वनारायणे नमः महाशूलाय नमः देवसेनाय नमः गुणाप्रिये नमः महारात्रे नमः पराग्ने नमः सदे नमः ऋषभनादिने नमः विद्याय नमः जय नमः जयदात्रे नमः निर्विज्ञानाय नमः सुरभिन्ये नमः गुणाम्बिकाय नमः गणोत्तमाय नमः महावीराय नमः परुषाय नमः अव्यावाय नमः बलाय नमः जगद्गुणाय नमः जगन्माते नमः जगन्मूर्ते नमः ओम जराधीराय नमः बुद्धिदाय नमः सिद्धिदात्रे नमः ओम नागपुराय नमः ओम नागपत्रे नमः ओम पराय नमः दैत्यान्ते नमः कृष्णावते नमः ओम मंगलासुरविग्रहाय नमः पुरुषान्तग्रहाय नमः ओम समाधिस्थाय नमः तपस्विन्ये नमः ओम देवी सदाय नमः ओम त्रिनेत्राय नमः सर्वेन्द्रियामोऽमृताय नमः सर्वभूतनमस्ते नमः हंसवाहिन्ये नमः विद्याय नमः ब्रह्मण्ये नमः ओम वेदत्ये नमः महालीलाय नमः ओम ब्रह्मण्ये नमः ओम बृहदत्ये नमः ओम ब्रह्माय नमः ब्रह्मभूते नमः अगाहारण्ये नमः हिरण्मयाय नमः महात्रे नमः संसारपरवर्तये नमः सुमालिन्ये नमः स्वरूपाय नमः बलस्वन्ये नमः ओम दारिण्ये नमः ओम मोहिन्ये नमः सर्वासवाय नमः सर्वप्रत्यक्षाक्षिण्ये नमः कुसुम्ये नमः चन्द्रावते नमः चन्द्रावत्नकामसामने नमः सत्तावृत्तिकरे नमः शुद्धाय नमः पवाप्रयाणाधिन्ये नमः जगदत्रे नमः जगन्मूर्ते नमः श्रीमूर्ते नमः मुदाश्रये नमः उमाश्रये नमः विश्वगाय नमः स्वर्गनाशिन्ये नमः अनाहराय नमः देवमण्डलिन्ये नमः काल्ये नमः पद्मनाभाय नमः सनातनाय नमः सदाकृत्ये नमः सर्वभूताय नमः देवे नमः ब्रह्ममूर्तिकाय नमः कृत्तिकाय नमः धन्यवादिन्ये नमः व्यामान्ये नमः प्रियावृत्ते नमः विश्वक्ते नमः परागते नमः शौर्याय नमः खण्डाधिपते नमः खण्डालोकेदावेवचिते नमः अभिज्ञाय नमः भिन्नमुक्ताय नमः वसुन्ये नमः वहत्ये नमः सर्वाध्याय नमः सर्वादोक्ते नमः बालिन्ये नमः निराधराय नमः निराहराय नमः निरङ्कुशावलोद्भवाय नमः सदास्ताय नमः उषादिवाय नमः भद्रन्ये नमः पद्मासुन्दर्ये नमः ओम परापराज्ञाय नमः महापुरुषाय नमः ओम परापराज्ञाय नमः विद्याय नमः विद्योजीवाय नमः गीताश्रयाय नमः विद्यामये नमः सहस्राक्षे नमः सहस्रावतात्मने नमः सहस्राश्रये नमः आसनाय नमः महेश्वरावास्याय नमः
वालिन्ये नमः सर्वया नमः व्याप्ताय नमः ओम जिह्मणे नमः ओम बेडिगाय नमः आत्मावेदिये नमः महास्मये नमः महामन्त्रे नमः महादेवमाय नमः ओम यमालक्ष्मी नमः सिंहाराय नमः ओम चेकीतनाय नमः पवित्रप्रभाय नमः विश्वेश्वराय नमः भागवत्ये नमः ओम सकलाय नमः ओम कालहारिण्ये नमः सर्वाविद्ये नमः सर्वावत्ये नमः प्रभाय नमः ओम दूराय नमः ओम गुहारिण्ये नमः ओम प्रलयाय नमः देवरात्रे नमः गंगाय नमः विश्वेश्वराय नमः कामदाय नमः कनकाय नमः कामदाय नमः संजीवप्रभवे नमः उज्जिलाय नमः ओम कालये नमः ओम वृत्ते नमः पुष्करिण्ये नमः सर्वेश्वराय नमः उदगात्रे नमः दूतिभूषाय नमः पंचामृतमासूत्राय नमः परमात्माय नमः अखिलेश्वराय नमः वर्णोदयाय नमः पार्वत्ये नमः वाग्मीज्ञाय नमः मनोजयाय नमः मनोहराय नमः महोत्सवाय नमः तमस्ये नमः वेदरूपिण्ये नमः वेदशक्त्ये नमः वेदमात्रे नमः वेदविद्याप्रकाशिन्ये नमः योगेश्वरेश्वराय नमः मयाय नमः महात्म्ये नमः महामयाय नमः विश्वामित्राय नमः श्रीमूर्ते नमः ओम ब्रह्मणे नमः ओम सदाशिवाय नमः सर्वज्ञे नमः नन्दिन्ये नमः ओम विद्याय नमः अन्नागोपाताय नमः ओम भारत्ये नमः ओम परमानंद नमः परावरावदे नमः सर्वापरावरावदे नमः ओम काम्ये नमः कामेश्वरेश्वराय नमः अनंतरंगाय नमः दुर्लेगाय नमः कनकाप्रभाय नमः पुष्पाय नमः धनात्माय नमः सुगंधाय नमः अन्नदायिने नमः श्रीक्रमावधाय नमः सरस्वत्यै नमः शिवाभ्याय नमः ओम सर्वभाय नमः धनादलक्ष्य नमः कान्ये नमः पिंगलोचनाय नमः कान्ताय नमः प्रभास्वरूपाय नमः अनिष्टाजयालोचनाय नमः इंद्राक्षय नमः सुजन्तस्थाय नमः शिवाय नमः मात्रे नमः वसुदेवाय नमः गिरिजाय नमः वसुदेवाय नमः नित्यमुक्ताय नमः निरन्तराय नमः वसुदेवाय नमः ओम कार्तिकेय नमः संजय नमः सुंदराय नमः कांदविग्रहाय नमः शरण्यवर्णाय नमः जगत्ये नमः वेदन्तरवत्ये नमः मंदाराधिवादाय नमः सारवाय नमः सर्वमालिन्ये नमः रत्नमालाय नमः रत्नगर्भाय नमः ओम पुष्णे नमः ओम विश्वभावाय नमः पद्माय नमः पद्माय नमः नित्यपुष्टाय नमः ओम रुद्रभवाय नमः ओम नारायणाय नमः कृष्णाय नमः सूर्यमात्रे नमः ओम वृषाप्रियाय नमः श्री महाकाली महालक्ष्मी महासरस्वती श्री बालाप्रभुदेवी कुंकुमार्चनपूजां च इति समर्पयामि। పట్టుకుంటున్నా జబ్బులో కింద పట్టుకోవాలి కానీ నేను బయట పట్టుకున్నాను కానీ అక్కడ దండం ఎలా సార్ అక్కడ కదా భయపడుతుంది అక్కడ అవుతుంది నాకు మొత్తం అక్కడ వాళ్ళు చెప్పేది నాకు ఎందుకు కొలుసు నీకు 10 ముహూర్తం నాకు 9:30 నాకు వాళ్ళతో మాట్లాడుతున్నాను ఒకళ్ళు మా సాయంత్రం 10 మనం ఇందులో దశంగలం గుగలాభాదం సగంధం 3 సార్లు తిప్పని అలాగా దశంగలం గుగలాభాదం సగంధం సోనారం కలసానికి కూడా అలా 3 సార్లు ఇచ్చినారు అమ్మవారికి కలసానికి కూడా అలా చేస్తాను ఓం దశంగలం గుగలాభాదం సగంధం సోనారం శ్రీ మహాకాళి మహాలక్ష్మి మహాసరస్వతి
బాలా త్రిపుసుందరదేవీర్మదావిక్తి ధూపమాగ్రాపయామి ధూపం సమర్పయామి. ఇసురు గట్టిగా వస్తుంది పొగ. రెండు చూపించారా అవి ఒకసారి వేసినా రాదు పొగ. నిప్పుల మీద కొంచెం కొంచెం వేసుకుంటే వస్తుంది. ఒకేసారి మీరు అంత దాని వేసినా రాదు. ఏ పులిగే కొంచెం కొంచెం వేస్తే వస్తుందండి. ఎక్కువ వేస్తే ఇలా చేస్తే జస్ట్ అలా కొంచెం స్లోగా వేస్తారు. బొగ్గులు ఉంటే సరిపోతుందా? కిందకి వెళ్ళిపోయి మొత్తం. అవి పట్టుకుంటారు మీరు ఎలా చూపించారు? పట్టుకెళ్తే అలా అలా చూపించుకుంటారు. నువ్వు పట్టుకెళ్ళదు అంతే అయిపోద్ది. అలా ప్రతి ఒక్కరికి నువ్వు పట్టుకెళ్ళి అలా చూపించి ఆయన దగ్గర తీసుకో. ఆయన మీకు కాయలు పట్టినాము చూపించిన ఒరే జాతర బాబు. దాంతో అలా ఇస్తాను చిన్నపెట్టి అలా ఇచ్చేసి సరిపోద్ది. దాంతో అలా ఇస్తారు అంతే కొద్దిగా లోపల ఇచ్చేది పెద్ద అక్కడ ఇలాగే మరి అలా వేస్తారు, ఇద్దరు వేస్తారు. మీరు ఎదురండి. ఏంటి ఏంటి ఇద్దరేయండి, ఇద్దరేయండి, ఇద్దరేయండి. కొబ్బరికాయ రావాలి మీరు తొందరగా. లేదా పూజ ఎదురండి అమ్మవారికి. ఇద్దరు వెళ్ళండి. అంత పథకం దా భవాని. చిన్నదాన్ని అక్కడ మళ్ళీ అమ్మవారు భవాని అమ్మవారి మీద పులుసు పులుసు కొట్టేసాం. విస్తరాకు బాబు, విస్తరాకు రావాలని వచ్చాను ఇక్కడికి. వినాయకుడు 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 వినాయకుడికి ఇది తెంపాలి. చాకి అమ్మా పట్టుకెళ్ళి ఎదురు వినాయకుడికి ముందు వినాయకుడికి ముందే నాకేసుకుంటారా? ముందే వినాయకుడికి వేయాలి. కత్తి పట్టుకొస్తున్నావా? రే ఇదిగో చాకిరి ఇదిగో ఉండు అక్కడ పెట్టి అక్కడ పెట్టి అక్కడ పెట్టి అక్కడ పెట్టి దీని మీద దీని మీద రే అక్కడ పెట్టి దాని మీద ఎట్టరా, దాని మీద ఎట్టరా పెట్టు. ఇంకే పట్టుకుంటా. యాంగిలర్ కట్టు బాలచంద్ర, యాంగిలర్కి యాంగిలర్కి ఒకసారి కరెక్ట్గా వచ్చింది. హలో పట్టలేదు కదా.